ओं भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवांसस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं शान्ति शान्ति शान्तिः। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वो तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्प्रधानी त्वं गुणत्रयातीतः त्वमवस्थालत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवस्वरं गुणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अरुधेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दोत्तररूपम् नादसन्धानम् सन्धिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निचित गायत्री छन्दा गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलेप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भोजं च शेष्ट्यादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः।
एतथर्वशीर्षंयोधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैरबाध्यते स सर्वत्र गुणमेधते स पञ्चमहापापात्मुच्यते सायमधीयानो दिवसकृतं पापं नाशयते सायं प्रातःप्रयुञ्जानो अपापो भवते सर्वात्राधीयानोपविघ्नो भवते धर्मार्थकाममोक्षं च विन्दते इदमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहादास्यति स पापीयान् भवते सहस्रावर्तनाध्येयं काममधीते त्वन्दमनेन साधयेत् अनेन गणपतिमभिषिञ्चते स वाग्मी भवते चतुर्थ्या मनस्वं जपते स विद्यावान् भवते इत्यथर्वणवाक्यम् ब्रह्माद्यावरणं विद्या न विवेदि कदाचनेते यो दुर्वाङ्कुरैर्यजते स वै श्रवणोपमो भवते यो लालिर्यजते स योषोवान् भवते स मेधावान् भवते यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति यस्याद्य समिद्भिर्यजते स सर्वं लभते अष्टो ब्राह्मणा सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवते सूर्यग्रहे महानद्या प्रतिभां सन्निधो वाजत्वा सिद्धमन्त्रो भवते महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्योपनिषदा। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवामहे तेजस्विनावधीतमस्तु मा विद्विषावहे। ॐ शान्ति शान्ति शान्तिः।